अथैकोनत्रिंशः सर्गः। समीक्ष्य विमलम् व्योमगतविद्युद्बलाहकम् सारसाकुलसङ्घुष्टम् रम्यज्योत्स्नानुलेपनम् समृद्धार्थम् च सुग्रीवम् मन्दधर्मार्थसङ्ग्रहम् अत्यर्थम् चासताम् मार्गमेकान्तगतमानसम् निवृत्तकार्यम् सिद्धार्थम् प्रमदाभिरतम् सदा प्राप्तवन्तमभिप्रेतान् सर्वानेव मनोरथान् स्वान् च पत्नीमभिप्रेताम् ताराम् चापि समीप्सिताम् विहरन्तमहोरात्रम् कृतार्थम् विगतज्वरम् क्रीडन्तमिव देवेशम् गन्धर्वाप्सरसाङ्गणैः मन्त्रिशून्यस्तकार्यम् च मन्त्रिणामनवेक्षकम् उच्छिन्नराज्यसन्देहम् कामवृत्तमिव स्थितम् निश्चितार्थोऽर्थतत्त्वज्ञः कालधर्मविशेषवित् प्रसाद्य वाक्यैर्विविधैर्हेतुमद्भिर्मनोरमैः वाक्यविद्वाक्यतत्त्वज्ञम् हरीशम् मारुतात्मजः हितम् तथ्यम् च पथ्यम् च सामधर्मार्थनीतिमत् प्रणयप्रीतिसंयुक्तम् विश्वासकृतनिश्चयम् हरीश्वरमुपागम्य हनूमान् वाक्यमब्रवीत् राज्यम् प्राप्तम् यशश्चैव कौली श्रीरभिवर्धिता मित्राणाम् सङ्ग्रहः शेषस्तद्भवान् कर्तुमर्हति यो हि मित्रेषु कालज्ञः सततम् साधु वर्तते तस्य राज्यम् च कीर्तिश्च प्रतापश्चापि वर्धते यस्य कोशश्च दण्डश्च मित्राण्यात्मा च भूमिपा समान्येतानि सर्वाणि सराज्यम् महदश्नुते तद्भवान् वृत्तसम्पन्नस्थितः पथि निरत्यये मित्रार्थमभिनीतार्थम् यथावत् कर्तुमर्हति सन्त्यज्य सर्वकर्माणि मित्रार्थे यो न वर्तते सम्भ्रमाद्विकृतोत्साहः सोऽनर्थेनावरुध्यते यो हि कालव्यतीतेषु मित्रकार्येषु वर्तते स कृत्वा महतोऽप्यर्थान्न मित्रार्थेन युज्यते तदिदम् मित्रकार्यम् नः कालातीतमरिन्दमा क्रियताम् राघवस्यैतद्वैदेह्याः परिमार्गणम् न च कालमतीतम् ते निवेदयति कालवित् त्वरमाणोऽपि सप्राज्ञस्तव राजन्वशानुगः कुलस्य हेतुस्फीतस्य दीर्घबन्धुश्च राघवः अप्रमेयप्रभावश्च स्वयम् चाप्रतिमो गुणैः तस्य त्वम् कुरु वैकार्यम् पूर्वम् तेन कृतम् तव हरीश्वरकपि श्रेष्ठानाज्ञापयितुमर्हसि न हि तावद्भवेत्कालो व्यतीतश्चोदनादृते चोदितस्य हि कार्यस्य भवेत्कालव्यतिक्रमः अकर्तुरपि कार्यस्य भवान् कर्ता हरीश्वर किम् पुनः प्रतिकर्तुस्ते राज्येन च वधेन च शक्तिमानति विक्रान्तो वानरर्षगणेश्वर कर्तुम् दाशरथेः प्रीतिमाज्ञायान् किम् नु सज्जसे कामम् खलु शरैः शक्तः सुरासुरमहोरगान् वशे दाशरथिः कर्तुम् त्वत्प्रतिज्ञामवेक्षते प्राणत्यागाविशङ्केन कृतम् तेन महत्प्रियम् तस्य मार्गामवैदेहीम् पृथिव्यामपि चाम्बरे देवदानवगन्धर्वा असुराः समरुद्गणाः न च यक्षा भयम् तस्य कुर्युः किमिव राक्षसाः तदेवम् शक्तियुक्तस्य पूर्वम् प्रतिकृतस्तथा रामस्यार्हसि पिङ्गेश कर्तुम् सर्वात्मना प्रियम् नाधस्तादवनौ नाप्सु गतिर्नोपरि चाम्बरे कस्यचित् सज्जतेऽस्माकम् कपीश्वर तवाज्ञया तदाज्ञापय कः किम् ते कुतो वापि व्यवस्यतु हरयो ह्यप्रधृष्यास्ते सन्ति कोट्यग्रतो नघ तस्य तद्वचनम् श्रुत्वा काले साधु निरूपितम् सुग्रीवः सत्त्वसम्पन्नश्चकारमतिमुत्तमाम् सन्धिदेशातिमतिमान् नीलम् नित्यकृतोद्यमम् दिक्षु सर्वासु सर्वेषाम् सैन्यानामुपसङ्ग्रहे यथा सेना समग्रामे यूथपालाश्च सर्वशः समागच्छन्त्यसङ्गेन सेनाग्र्येण तथा कुरु ये त्वन्तपालाः प्लवगाः शीघ्रगाव्यवसायिनः
समानयन्तु ते शीघ्रम् त्वरिताः शासनान्मम स्वयम् चानन्तरम् कार्यम् भवानेवानुपश्यतु त्रिपञ्चरात्रादूर्ध्वम् यः प्राप्नुयादिह वानरः तस्य प्राणान्तिको दण्डो नात्र कार्या विचारणा हरींश्च वृद्धानुपयातु साङ्गदो भवान् ममाज्ञामधिकृत्य निश्चितम् इति व्यवस्थाम् हरिपुङ्गवेश्वरो विधाय वेश्म प्रविवेश वीर्यवान् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 29 सर्गः।